अङ्कोलं निजबीजसन्ततिः अङ्कोलं निजबीजसन्ततिः रयस्कान्तोपलं सूचिका रयस्कान्तोपलं सूचिका स्वाध्वीनैजविभुं लताक्षितिरुहं स्वाध्वीनैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते सा भक्तिरित्युच्यते अङ्कोलं निजबीजसन्ततिः रयस्कान्तोपलं सूचिका स्वाध्वीनैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकम् आनन्दाश्रुभिरातनोति पुलकम् नैर्मल्यतश्चादनं नैर्मल्यतश्चादनं वाचा शङ्खमुखे स्थितैश्च वाचा शङ्खमुखे स्थितैश्च जठरापूर्तिं चरित्रामृतैः जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति भक्तिजननी भक्तार्भकं रक्षति आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखे स्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपतेः मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते अङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोः गण्डूशाम्बुनिषेचनं पुररिपोः दिव्याभिषेकायते दिव्याभिषेकायते किञ्चिद्भक्षितमांसकेशकबलं किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तिः किन्न करोत्यहो वनचरो भक्तावतंसायते भक्तावतंसायते मार्गावर्तितपादुका पशुपतेः
अङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोः दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृत्पर्यटनं नमत्सुरशिरः कोटिरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किङ्गोर्जितं मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृत्पर्यटनं नमःसुरशिरः कोटिरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किङ्गोर्जितं मच्चेतो मणिपादुकाविहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधोस्तनोति निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्।